వజ్రభావి శ్రీ భీమరామ మల్లికార్జున స్వామి దేవాలయం ముంచేస్తున్న గణపతినాథుడు సుబ్రహ్మణ్యేశ్వర స్వామి. ब्रह्मण्यो देवं शिवा सहस्रजे नमो नमः देवता शरणं भवये दिवाकरः देवताभ्यो नमो नमः लक्ष्मीं वासरः देवं यदायुः स्वस्तिनो रुद्रस्य शरणं भव देवताभ्यां नमो नमः शिरसा शरणं सदा गौर्यै नमः शान्ताय नमः ॐ रुद्रस्य भागेन देवं यदायुः स्वस्तिनो महादेवं ॐ शिवाय नमः ॐ रुद्राय नमः महादेवाय नमः दिव्यस्वरूपायामृते नमः देवताभ्यां नमो नमः दिव्यं महादेवताभ्यां देवैः देवताकृतये नमो नमः दिव्यं पार्श्वये ध्यायेति वासरः दिव्यं महादेवताभ्यां नमो नमः श्रीमहादिव्यं देवताचरणम् ॐ नमो नमः यस्य शरणं भवायायेति वासरः दिव्यं प्रणमे वेदः देवम् ॐ शिवरुद्रस्य शरणं भवाहं ध्यायेति वासरः देवताभ्यां नमो नमः देवं पार्श्वये रुद्रस्य शरणं भव देवतात्मानः दिव्यं शिवसहस्रजे नमो नमः देवं ऋषये वेदः देवताभ्यां नमो नमः ॐ लक्ष्मीं वासरः दिव्यं देवताभ्यां नमो नमः दिव्यं देवतयेभ्यां नमो नमः यस्य शरणं भवन्तु देवं शिरसाभ्यां नमो नमः श्रियं यस्यात्मानः देवताभ्यो नमो नमः आयुष्यमात्मानं च देवं यथास्नानं महादेवताभ्यां नमो नमः यस्यात्मानं च दिव्यं शतासहस्रजे नमो नमः दिव्यं देवताभ्यां नमो नमः लक्ष्मीं वासरः दिव्यं प्रयच्छवे ॐ रुद्रस्य शरणं भवतु देवम् आजन्माकृतये नमः ॐ शिवाय नमः ॐ रुद्राय नमः नीलकण्ठाय नमः मृत्युञ्जयाय नमः सर्वेश्वराय नमः सदाशिवाय नमः हृदयस्माव्यैर्तमः सोमामृतः देवम् देवताभ्यां नमो नमः दिव्यं परात्मनः दिव्यं देवये आभ्यां नमो नमः दिव्यं देवता शरणं भवन्तु देवयं दिव्यस्वरूपायामृतः देवं पारायणो देवताभ्यां नमो नमः दिव्यं देवता शरणं भवन्तु देवयहं दिव्यं महादेवताभ्यो नमो नमः देवं दिव्यं महादेवताभ्यां नमो नमः यस्य शरणं महादेवताभ्यां नमो नमः लक्ष्मीं वासरः शुभागमनार्थाय देवं शिरस्य शरणं सदा गौरीर्वासयाभ्यां नमो नमः देवं यथास्थानं ब्रह्मणो देवस्य पृथ्वीदेवताभ्यां नमो नमः शिरसा शरणं सदा गौरीर्वासयाभ्यां नमो नमः देवताभ्यां नमो नमः दिव्यं ध्यायेति वासरः दिव्यस्वरूपाय देवताभ्यां नमो नमः लक्ष्मीं वासरः देवताभ्यां नमः दिव्यस्वरूपायामृते नमः देवं
सहस्रये देवताभ्यां नमो नमः रुद्रस्मव्यक्रमस्तोमामृतः देवयम् दिव्याचरणं भवन्तु देवं शतसहस्रये नमो नमः देवं शिरसाभ्यां नमः दिव्यम् आराजनो देवताभ्यां नमो नमः यस्य शरणं भवन्तु देवं शतसहस्रये नमः शिवायेति बीजं नमः शिवायेति कीलकं रौद्रेण नालीकेन पाहि माग्रे वसता दिव्यं परमब्रह्मणे नमः लक्ष्मीं वासरः दिव्यस्वरूपाय अनन्ताय नमः देवं यथास्थानं ब्रह्मणो देवस्याः पृथ्वीदेवताभ्यां नमो नमः यस्य वाचरणं भवं देवताभ्यां नमो नमः आयुष्यमात्मानः दिव्यं प्रणतोऽस्मि अमृते नमः देवं यथायुः स्वस्तिनो रुद्रस्याचरणम् ॐ श्रीमहादेवताभ्यां नमो नमः यायेति वासरः दिव्यं प्रणमे या देवताभ्यां नमो नमः यस्य माचरणं भवयेति वासरः ॐ लक्ष्मीं वासरः दिव्यं प्रयश्च मे रुद्रं महादेवताभ्यो नमो नमः ॐ नमः शिवाय शिवाय रुद्रवेशाय महादेवाय रुद्रायामृतम् त्रिधलं त्रिगुणाकारं त्रिनेत्रं च त्रिकायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाकैर्भिर्वपत्रैश्चाशुद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम् काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् పుష్పభావి శ్రీ విరమరామ మల్లికార్జున స్వామి దేవాలయంలో మల్లన్న స్వామికి జరుగుతున్న పూజలు చూడండి. ఓం నమ శివాయ అని కామెంట్ చేయండి. पालभागेन रुद्रं पालभागेन देवं न विधान्तरः देवं प्रणमस्यः दिव्यं परमेश्वरीं जगदीश्वरीं तां रुद्रभैरवी गणनायकीं जगदीश्वरीं तां रुद्राशरणम् ॐ नमः शिवाय महादेवताभ्यां नमो नमः दिव्यस्वरूपाय ॐ सर्वदेवताभ्यां नमो नमः आयुष्यमात्मानं च देवं यथायुः स्वस्तिनो रुद्रस्याचरणं भवतु देवताभ्यां नमो नमः देवम् दिव्यं परमात्मने అక్కడ ఆర్తి ఇచ్చేది చూడండి. హర హర మహాదేవ శంభో శంకర. ఓం నమ శివాయ. ओम लक्ष्मी वासरः देवताभ्यां नमः दिव्यं पाराजनो देवताभ्यां नमो नमः देवं
सर्वदेव्या शरणं भवन्तु देवीं सदा सहस्रजे नमो नमः देवीं पारायणः देवताभ्यां नमो नमः देवं देवेश्वम्भराशरणं महादेवं ऋषजे वेदः देवताभ्यां नमो नमः धूपामो शिवलिंग दुर्जान भंगा शिव दुर्जान भंगा ధూపాము శివలింగ దుర్జాన భంగా అలా కర్పూరం ఉంటుంది చూడమ్మా దుర్జాన భంగా శివ దుర్జాన భంగా ధూపాము ఇష్టలింగ నీకు शिव सांब शिवमूर्ति शृंगारवर्ति शिव शृंगारवर्ति बहुजन्मा तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्राय प्रचोदयात् आनन्दकर्पूरमङ्गल नीराजनं समर्पयामि श्री शिवराम्बिका मल्लिकार्जुन महास्वामिने नमः आनन्द कर्पूरमङ्गल नीराजनं समर्पयामि अघोरेभ्यः घोरघोरतरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्राय प्रचोदयात्। सर्वदा शरणं भवन्तु देवं सर्वदा नित्याभ्यां नमो नमः रामया देवं अनुराधये नमः देवं
దండం పెట్టుకొని వచ్చేసేయడము. ఓం సర్వదేవతా శరణం భవంతు శ్రీహం దేవతాభ్యాం అమ్మ అక్కడ ఏం చేయదు, మీరు దండం పెట్టుకొని వచ్చేసి లోపల ఏం పెట్టడం చేయలేదు, దండం పెట్టుకొని వచ్చేసి. సకల విద్యానుగ్రహాకటాక్షసిద్ధిరస్తు. హర హర మహాదేవ శంభో శంకర. ఓం నమ శివాయ. ఓం నమ శివాయ. ఓం నమ శివాయ.